अथ त्रिचत्वारिंशोऽध्यायः। श्रीशुक उवाच, अथ कृष्णश्च रामश्च कृतशौचो परन्तप मल्लदुन्दुभिर्निर्घोषं श्रुत्वा द्रष्टुमुपेयतुः रङ्गद्वारं समासाद्य तस्मिन्नागमवस्थितम्। अपश्यत्कुवलयापीडं कृष्णोऽम्बष्टप्रचोदितम् बद्ध्वा परिकरं शौरिः समुह्य कुटिलालकान् उवाच हस्तिपं वाचा मेघनादगभीरया अम्बष्टाम्बष्टमार्गं नो देह्यपक्रममाचिरं नो चेत् स्वकुञ्जरं त्वाद्य नयामीयमसाधनम्। एवं निर्भत्सितोऽम्बष्टः कुपितकोपितं गजं चोदयामास कृष्णाय कालान्तकयमोपमं करेन्द्रस्तमभिद्रुत्य करेण तरसाग्रहीत् कराद्विगलितः सोमुं निहत्याङ्ग्रिष्वलीयत। संक्रुद्धस्तमचक्षाणो घ्राणदृष्टिस केशवं परामृषत्पुष्करेण सप्रसह्य विनिर्गतः पुच्छे प्रगृह्यातिबलम् धनुष पञ्चविंशतिं विचकर्ष यथा नागं सुपर्ण इव लीलया सपर्यावर्तमानेन सव्यदक्षिणतोच्युतः बभ्राम भ्राम्यमाणेन गोवत्सेनेव बालकः ततोऽभिमुखमभ्येत्य पाणिनाहत्य वारणं प्राद्रवन् पातयामास स्पृश्यमानपदे पदे सद्धावन् क्रीडया भूमौ पतित्वा सह सुत्थितः तं मत्वा पतितं क्रुद्धो दन्ताभ्यां सोहनक्षितिं स्वविक्रमे प्रतिहते कुञ्जरेन्द्रोऽत्यमर्षितः चोद्यमानो मामात्रैः कृष्णमप्यद्रवदृशा तमापतन्तमासाद्य भगवान् मधुसूदनः निगृह्य पाणिनाहस्तं पातयामास भूतले पतितस्य पदाक्रम्य मृगेन्द्र इव लीलया दन्तमुत्पाट्य तेनेभं अस्तिपांश्चाहनद्धरिः मृतकं द्विपमुत्सृज्य दन्तपाणी समाविशत् अंसन्यस्तवेशानोऽसृङ्मदबिन्दुभिरङ्कितः विरूढस्वेदकणिकावदनाम्बुरुहो बभौ व्रतो गोपैकतिपयैर्बलदेवजनार्दनो
रङ्गं विवेशतो राजन् गजदन्तवरायुधौ मल्लानामशर्णिर्नृणां नरवरः स्त्रीणां स्मरो मूर्तिमान् गोपानां स्वजनो सतां क्षितिभुजां शास्ता स्वपित्रो शिशुः मृत्युर्भोजपतेर्विराडविदुषां तत्त्वं परं योगिनां वृष्णीनां परदेवतेति विदितो रङ्गं गतः साग्रजः हतं कुवलया पीडं दृष्ट्वा तावपि दुर्जयो कंसो मनस्व्यपि तदा मृषमुत्पिविजेन्नृप तौरेजतो रङ्गगतो महाभुजो विचित्रवेषाभरणस्रगम्बरो यथा नटा उत्तमवेषधारिणो मनक्षिपन्तो प्रभया निरीक्षता उत्तम पुरुषौ जना मञ्चस्थिता नागरराष्ट्रकाण्डृप प्रहर्षवेगोत्कलितेक्षनाननाः पपूर्णतृप्ता नयनैस्तदाननम् पिबन्त इव चक्षुर्भ्यां लिहन्त इव जिह्वया जिग्रन्त इव नासाभ्यां श्लिष्यन्त इव बाहुभिः ऊचु परस्परं ते वै यथा दृष्टं यथा श्रुतं तद्रूपगुणमाधुर्य प्रागल्भ्य स्मारिता इव एतो भगवतः साक्षाद्धरेर्नारायणस्य हि अवतीर्णाविहांशेन वसुदेवस्य वेश्मणि एष वै किल देवक्यां जातो नीतश्च गोकुलं कालमेतं वसन्गूढो ववृदे नन्दवेश्मणि पूतनानेन नीतान्तं चक्रवातश्च दानवः अर्जुनो गुह्य खक्केशे धेनुकोऽन्ये च तद्विधाः गावः सपालाये तेन दावाग्ने परिमोचिताः कालियोदमितः सर्प इन्द्रश्च विमदकृतः सप्ताहमेकहस्तेन धृतो द्रिप्रवरो मुणा वर्षवाता शनिभ्यश्च परित्रातं च गोकुलम् गोप्योऽस्य नित्यमुदितहसितप्रेक्षणं मुखम् पश्यन्त्यो विविधां स्तापां स्तरन्ति स्माश्रमं मुदा वदन्त्यनेन वंशोऽयं यदो सुबहु विश्रुतः श्रियं यशो महत्त्वं च लप्स्यते परिरक्षितः अयं चास्याग्रजश्रीमान् रामकमललोचनः प्रलम्बो निहतो येन वत्सको ये बकादयः जनेष्वेवं ब्रुवाणेषु तूर्येषु निनदत्सु च
कृष्णरामो समाभाष्य चाणूरो वाक्यमब्रवीत् हे नन्द सूनो हे राम भवन्तो वीर सम्मतो नियुद्ध कुशलो श्रुत्वा राज्ञाहूतो दिदृक्षुणाम् प्रियं राज्ञ प्रकुर्वन्त्यः श्रेयो विन्दन्ति वै प्रजाः मनसा कर्मणा वाचा विपरीतमतोऽन्यथा नित्यं प्रमोदिता गोपा वत्सबाला यथा स्फुटं वनेशो मल्लयुद्धेन क्रीडन्तश्चारयन्ति गाः तस्माद्राज्ञप्रियं योऽयं वयं च करवामहे भूतानि न प्रसीदन्ते सर्वभूतमयो नृपः तन्ने शम्याब्रवीत् कृष्णो देशकालोचितं वचः नियुद्धमात्मनोऽभीष्टं मन्यमानोऽभिनन्द्य च प्रजाभोजपतेरस्य वयं चापि वनेचराः करवामप्रियं नित्यं तन्न परमनुग्रहः बाला वयं तुल्यबलैः क्रीडिष्यामो यथोचितं भविन्नियुद्धं माधर्मः स्पृशेन्मल्ल सभासदः चानूर उवाच न बालो न किशोरस्त्वं बलश्च बलीनाम्बरः लीलये भोहतो येन सहस्रद्विपसत्वभृत् तस्माद्भवद्व्याबलिभिर्योद्धव्यं नानयोऽत्र वै मयि विक्रमवार्ष्णेय बलेन सह मुष्टिकः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे कुवलयापीडवधो नाम त्रिचत्वारिंशोऽध्यायः।